श्रीगुरुभ्यो नमः हरिः ॐ गणानान्त्वा गणपतिगम् हवामहे कविम् कवीनामुपमश्रवस्तमम् ज्येष्ठराजम् ब्रह्मणाम् ब्रह्मणस्पत आनशृण्वनोतिभिः सीदसादनम् महागणपतये नमः प्रणो देवी सरस्वती वाजेभिर्वाजिनीवती धीनाममित्र्यवतु वाग्देव्यै नमः ओ आदून इन्द्रक्षुमन्तन् चित्रङ्ग्राभम् सङ्गृभाज दक्षिणेना विद्माहि त्वा तु वि कूर्मिन्तु विदेष्णन्तु वि मघम् तु विमात्रमवो अभिः न हि त्वा आशूरदेवानमर्ता आसोदित्सन्तम् भीमन्नगाम् वारयन्ते एतोन्विन्द्रम् स्तवमेषा नस्व न राधसा प्रस्तो ओषदुपगासिषश्रवत्सा मगीयमा आनम् अभिराधसा जुगुरत् आनो अभरदक्षिणेनाभिसंयेन प्रमृषा इन्द्रमानो वसोर्निर्भाक् उपक्रमस्वा भरधिषाधिष्णो जना जनानाम् अदा आशुष्टरस्य वेदाः इन्द्रय उनुते अस्ति वाजो विप्रे एभिः स निः अस्माभिः सुतम् सनुहि सद्योजुपस्ते वाजा अस्मभ्यम् विश्वश्च इन्द्राः वशैश्च भक्षो जरन्ते गणानान्त्वा गणपतिम् हवामहे कविम् कवीनामुपमश्रवस्तमम् ज्येष्ठराजम् ब्रह्मणाम् ब्रह्मणस्पत आनः शृण्वन् नोतिभिः सीदसादनम् निषु सी गणपते गणेषु त्वा मा न ऋते त्वत्क्रियते किञ्च नारे महामर्कम् मघवन् चित्रमर्च अभिख्यानो मघवन्नाधमानान् सखे बोधि वसुपते सखीनाम् रणम् कृधि भक्ते जिदा भजाराजे अस्मान् ॐ शान्तिः शान्तिः शान्ति श्रीगुरुभ्यो नमः हरिः वो हिरण्यवर्णाम् हरिणीम् सुवर्णरजतः स्रजाम् चन्द्राम् हिरण्मयीम् लक्ष्मीम् जातवेदो भावः ताम् लक्ष्मी लक्ष्मीमनपगामिनी यस्याम् हिरण्यम् विन्देयम् गामश्वम् पुरुषानहम् अश्वपूर्वाम् रथमध्याम् हस्तिनाथप्रबोधिनीम् श्रियम् देवीमुपह्मये श्रीर्मा देवीजुषताम् कांसोऽस्मिताम् हिरण्यप्राकारामार्द्राम् ज्वलन्तीम् दृप्ताम् तर्पयन्तीम् पद्मे स्थिताम् पद्मवर्णान्तामिहोपः पये श्रियम् चन्द्राम् प्रभासाम् यशसा ज्वलन्तीम् श्रियम् लोके देवजुष्टामुदाराम् म् पद्मिनीमीम् शरणमहम् प्रपद्ये लक्ष्मीर्मेनस्य ताम् लक्ष्मीर त्वाम् वृणे आयत्यवर्णे तपसोऽधि जातो वनस्पतिस्तव वृक्षोऽथ वा बिल्वः तस्य फलानि तपसानुदन्तु मायान्तरायाश्च बाह्या अलक्ष्मीः उपैतु माम् देव सख कीर्तिश्च मणिनाशः प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन्कीर्तिवृद्धिम् ददातु मे क्षुप्पाशामलाम् ज्येष्ठामलक्ष्मीर्नाशयाम्यहम् अभूतिमसमृद्धिम् च सर्वान्निर्नुद मे गृहात् गन्धद्वाराम् दुराधर्षाम् नित्यपुष्टाम् करेषिणी ईश्वरेण सर्वभूतानाम् त्वा विभोपः पयेश्वयम् मानसः काभवाकूतिम् वाचः सत्यमसीमहि पशूनागुम् रूपमन्नस्य मयि श्रीश्रयताम् यशः कर्दमेन प्रजाभूता मयि सम्भव कर्दमा श्रियम् वासय मे कुले मातरम् पद्ममालिनीम् आपसृजन्तु सृजन्तु स्निग्धानि मे गृहे निच देवीम् मातरम् श्रियम् वासय मे कुले आर्द्राम् पुष्करिणीम् पुष्टिम् पिङ्गलाम् पद्ममालिनीम् चन्द्राम् हिरण्मयीम् लक्ष्मीम् जातवेदो ममावहा आर्द्राम् यःकरिणीम् यष्टिम् सुवर्णाम् हेममालिनीम् सूर्याम् हिरण्मयीम् लक्ष्मीम् जातवेदो ममावहा आवहजातवेदो लक्ष्मीमनपगामिनी यस्याम् हिरण्यम् प्रभूतम् गावो दास्यो विन्देयम् पुरुषारहम् यस्व प्रयतो भूत्वा जुभूया दाद्यमन्वहम् श्रियः पञ्चदशचञ्च श्रीकामस्ततम् जपेत् आनन्दः कर्दमश्चैवेव चिक्लीट इद विश्रुता अर्षयस्ते त्रयः पुत्रा स्वयम् श्रीदेवि देवता पद्मासने पद्मगूरु पद्माक्षी पद्मसम्भवे त्वम् माम् भजस्व पद्माक्षी येन सौख्यम् लभाम्यहम् अश्वदायि च गोदायि धनदायि महाधने धनम् मेजुषताम् देवीम् सर्वकामार्थसिद्धये पुत्रपौत्रधनम् धान्यम् हस्त विगोरथम् प्रजानाम् भवसि माता आयुष्मन्तम् करोतु माम् चन्द्राभाम् लक्ष्मीमीशानाम् सूर्याभाम् श्रियमीश्वरीम् चन्द्रसूर्याग्निसर्वाभाम् श्रीमहालक्ष्मीमुपास्महे धनमग्निर्धनम् वायुर्धनम् सूर्योधनम् वसुः धनमिन्द्रो बृहस्पतिर्वरुणम् धनमश्नुते वैनतेयसोमम् पिब सोमम् पिबतु वृत्रः सोमम् धनस्य सोमिनोमयम् ददातु सोमिनि न क्रोधो न च मासर्यम् न लोभो नाशुभामतिः भामन्ति कृतपुण्यानाम् भक्तानाम् श्रीसूक्तम् वर्षन्तु ते विभावरि दिवो अभ्रस्य विद्युतः रोहन्तु सर्वपि जान्यवब्रह्म द्विषो जहि पद्मप्रिये पद्मिनि पद्महस्ते पद्मालये पद्मदलायताक्षि विश्वप्रिये विष्णुमनोऽनुकूले त्वत्पादपद्मम् मयि सन्निधत्स्व या सा पद्मासनस्था विपुलकटितटी पद्मपत्रायताक्षी गम्भीरावर्तनाभिस्तनभरनमिता सुभ्रवस्त्रोत्तरीया लक्ष्मीर्दिव्यैर्गजेन्द्रैर्मणिगणखचितैः स्नापिता हेमकुम्भैः नित्यम् सा पद्महस्ता मम वसतु गृहे सर्वमाङ्गल्ययुक्ता लक्ष्मीम् क्षीरसमुद्रराजतनयाम् श्रीरङ्गधामेश्वरीम् शीभूत समस्त देव वनिताम् लोकैकदीपाङ्कुराम् श्रीमन्मन्द कटाक्षलब्धविभव ब्रह्मेन्द्र गङ्गाधराम् त्वाम् त्रैरोक्य कुटुम्बिनीम् सरसिजाम् वन्दे मुकुन्द प्रियाम् शुद्धलक्ष्मीर्मोक्षलक्ष्मीर्जयलक्ष्मीः सरस्वती श्रीर्लक्ष्मीर्वरलक्ष्मीश्च प्रसन्ना मम सर्वदा वराङ्कुशौ पाशमभीतिमुद्राम् करैवहन्तीम् कमलासनस्थाम् बालार्ककोटिप्रतिभाम् त्रिनेत्राम् भयेऽहमम्बाम् जगदीश्वरीन्ताम् सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधके शरण्ये त्रयम्बके देवी नारायणि नमोऽस्तु ते महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मीः प्रचोदयात्